ॐ लक्ष्मी नमः ॐ लक्ष्मीं नमः ॐ लक्ष्मी नृसिंहाय नमः लक्ष्मीनृसिंह पूर्वा सन्ध्या प्रवर्तते उत्तिष्ठ नरकेसरी कर्तव्यम् दैव श्रीलक्ष्मी नृसिंह पूर्वा सन्ध्या प्रवर्तते उत्तिष्ठ नरकेसरी कर्तव्यम् दैव मान्हिकम् उत्तिष्ठोत्तिष्ठ गोविन्द उत्तिष्ठ गरुडध्वजा ಉತ್ಷ್ಟ ಕಮಲಾ ಕಾಂ ಕುರು ಉತ್ಷ್ಠೋತ್ಷ್ಟ ಗೋವಿಂದ ಉತ್ಷ್ಟ ಗರುಡ ಧ್ವಜ ಉತ್ಷ್ಟ ಕಮಲ ಕಾಂತ ತ್ರೈಲೋಕ್ಯಂ ಮಂಗಳ್ರೀಲಕ್ಷ್ಮೀ ಅದರ ಸುಧಾರ ಸಪಾನ ಮೌನೀಂದ್ರ ವಂದಿತ ಪದಾಬು ಚಕ್ರಹಸ್ತ प्रह्लाद वरद योगीश्वर हृदय भृङ्गा श्रीलक्ष्मी नृसिंहा तव सुप्रभातम् गम्भीर विक्रम हतोज्ज्वलकस्य भूपा प्रह्लाद रक्षक दया जलदे मुकुन्दा सत्तत्वमोधन भक्तावधान्य भूजा श्रीलक्ष्मी नृसिंहा तव सुप्रभातम् ज्वाला नृसिंह करुणामय दिव्यमूर्ते योगाभिनन्दन नृसिंह दया समुद्रा यादात्रिनाथ शरणागत पारिजाता श्रीलक्ष्मी नृसिंहा तव सुप्रभातम् गोविन्द केशव जनाथ न वासुदेवा विश्वेश्व विश्व मधुसूदन विश्वरूपा श्रीपद्मनाभपुरुषोत्तम विष्णुमूर्ते श्रीलक्ष्मी नृसिंहा तव सुप्रभातम् वेदान् समस्तान् खलु शास्त्रगर्भान् विद्यां बलं कीर्तिमतीं च लक्ष्मी यस्य प्रसादात् पुरुषा लभन्ते श्रीलक्ष्मी नृसिंहा तव सुप्रभातम् पद्मे समित्र स गतालि वर्गाः हर्तुम् श्रियम् कुवलयस्य निजाङ्गलक्ष्म्या भेरी निनादमिव बिभ्रति श्रीलक्ष्मी नृसिंहा तव सुप्रभातम् सिंहाचलेश अहो विलकदिरिवासा गटिकाद्रिवासा, द्रिवासा चोळिङ्गरेश महेशा मङ्गलगिरिवासा पेरुसिलनिवासा श्रीलक्ष्मी नृसिंहा तव सुप्रभातम् श्रीरङ्गवेङ्कटमहीधर हस्तिशैला श्री सत्त्वनिकेतनानि स्थानानि ते किल वदन्ति परावराज्ञाः श्रीलक्ष्मी नृसिंहा तव सुप्रभातम् ब्रह्मादया सुरवरा मुनिपुङ्गवाश्चा त्वां सेवितुं विविध मङ्गलवस्तु हस्ताः द्वारे वसन्ति नृसिंह भवाब्धि पोता श्रीलक्ष्मी नृसिंहा तव सुप्रभातम् शुभमन्दिर कल्पवल्ली पद्मालये जननी पद्मभवादिवन्द्ये भक्ताधिभञ्जनि दयामय दिव्यरूपे श्रीलक्ष्मी नृसिंहा तव सुप्रभातम् प्रह्लादनारद पराशर पुण्डरीका व्यासादिभक्त रसिका भवदीय सेवा वाचत् अनन्य हृदया करुणा समुद्रा श्रीलक्ष्मीनृसिंहा तव सुप्रभातम् स्वामिन् सुरेश मधुरेश समाहितार्धा ज्ञानप्रवीण विनतावनजागुरुका सर्वज्ञ सन्तत समीरित सर्ववृत्ता श्रीलक्ष्मीनृसिंहा तव सुप्रभातम् प्रह्लाद रक्षण निदान कृतावतारा मुग्धस्वकीय न करैस्कुटितारिवक्षा सर्वाभिवन्द्य निज श्रीलक्ष्मी नृसिंहा तव सुप्रभातम् ब्रह्मादया सुरवरा मुनिपुङ्गवाश्चा त्वाम् सेवितुम् विविध मङ्गलवस्तु हस्ता द्वारे वसन्ति नृसिंह भवाब्धि पोता श्रीलक्ष्मि तव सुप्रभातम् श्री यादवादृशिखरे सिंहाचले च शुभ मङ्गल सैलराजे वेदाचलादिगिरिमूर्धसु सुस्थितोऽसि श्रीलक्ष्मी नृसिंहा तव सुप्रभातम् लक्ष्मी नृसिंह जगदीश सुरेश विष्णो जिष्णो जनार्दन परात्पर विश्वरूपा विश्वप्रभात करणाय कृतावतारा श्रीलक्ष्मी नृसिंहा तव सुप्रभातम् वाराणसी प्रदित विष्णुपदी प्रयागा विख्यात विश्वनत सद्घटिका च नेन्द्रा सम्प्रार्थितार्थ परिदान कृतैकदीक्षा श्रीलक्ष्मी नृसिंहा तव वक्षो विहार रसिके क्षीराम्बुरासितनये श्रितकल्पवल्ली श्रीलक्ष्मी नृसिंहा तव सुप्रभातम् सप्तर्षि सङ्घकृत संस्तुति सुप्रसन्ना श्रीमन् नृसिंह गुणरूप रमामहीभ्या साकं नृसिंह गिरिसत्त्वकृताधिवासा श्रीलक्ष्मी नृसिंहा तव सुप्रभातम् अत्यादिका मुनिगणा विरचय्य सञ्या दिव्यस्रवन्मथु करीकसरोरुहाणि पादार्पणाय परिगृह्य पुरप्रपन्नाः श्रीलक्ष्मी नृसिंहा तव सुप्रभातम् ज्वाला नृसिंह करुणामय दिव्यमूर्ते योगाभिनन्दन नृसिंह दया समुद्रा यादगिरिनाथ शरणागत पारिजाता श्रीलक्ष्मीनृसिंहा तव सुप्रभातम् दिव्यावतार दशके नरसिंहते तु दिव्यावतार महिमा न हि देव गम्या प्रह्लाददानव शिशोकिल भक्तिगम्या श्रीलक्ष्मी नृसिंहा तव सुप्रभातम् भक्ता त्वदीय पद पङ्कज सक्त चित्ता कायम् विधाय तव कन्धर मन्दिराग्रे श्रयन्ते श्रीलक्ष्मी तव सुप्रभातम् इत्थम् लक्ष्मी नृसिंह सुप्रभातम् ये मानवा प्रतिदिनम् पठितम् प्रवृत्ताः तेषाम् प्रभात समये स्मृतिरङ्गभाजा प्रज्ञां परार्थ सुलभां परमां प्रसूते इत्तम् लक्ष्मी नृसिंह सुप्रभातम् ये मानवा प्रतिदिनं पठितं प्रवृत्ता तेषाम् प्रभात समये स्मृतिरङ्गभाजा प्रज्ञां परार्थ सुलभां परमां प्रसूते लक्ष्मीनृसिंहाय um, नमः शैला यादगिरीश्वर श्रीधर श्री नारायण श्रीहरिगोविन्द विजयी महीधर हस्ति हस्तिशैला यादगिरीश्वर श्रीधर श्री नारायण श्रीहरिगोविन्द विजयी लक्ष्मीपते ज्वाला नृसिंहमहोदरभीकर हे श्रीनाथ लक्ष्मीपते प्रह्लाद प्रिया हरि श्रीविजयीभवनृसिंहलक्ष्मीपते नारायणमाधवगोविन्द वेंकट नृसिंह अहो बिलवास गोविन्दहरे विजयीभवर्षसिंहलक्ष्मिपते अभिराम गुणाकरदाशरथे जगदेकदनुर्धरधीरमते रघुनायक राम रमेश विभो विजयीभवनसिंहलक्ष्मिपते सिंहाचलेशमङ्गल चैलपते वेदाचलगिरिवरलक्ष्मिपते घटिकोचलक्ष्मि मनोहर श्री श्रीविजयी भव नृसिंहलक्ष्मिपते प्रह्लाद पराशर नारद श्री महर्षि प्रिया हरी शरणागत वत्सल हरि शरणागतवत्सलसारनिधे विजयी भवनृसिंहलक्ष्मिपते श्रीलक्ष्मीमन्दिरसुन्दर श्रीनरसिंहागोविन्दमाधव हे अतिभीकरलोचनलोकपते विजयीभवनृसिंहलक्ष्मीपते यादगिरीशुभमन्दिर कल्पवल्ली पद्मालय जननी पद्मप्रिये नारायणहृदयनिवासिनि श्रीविजयी भवनृसिंहलक्ष्मिपते विना नारसिंहं ननाथो ननाध सदा नारसिंहं स्मरामि स्मरामि हरे नारसिंह प्रसीद प्रसीद प्रियं नारसिंह प्रयच्छ प्रयच्छ अहं दूरतस्ते पदाम्भोजयुक्म प्रणामे चयागत्य सेवां करोमि सकृत्सेवया नित्यसेवा फलं त्वम् प्रयच्छ प्रयच्छ प्रभो नरसिंह अज्ञानिना मया दोषा शेषान् विहितान् हरे क्षमस्वत्त्वम् क्षमस्वत्वम् यादगिरिशिखामणे अज्ञानिना मया दोषा शेषान् विहितान् हरे क्षमस्वत्वं क्षमस्वत्त्वम् यादगिरिशिखामणे ॐ ीन् नमः ॐ नमः ॐ लक्ष्मीन्द्रसिंहाय नमः श्रीयादगिरिक्षेत्रनिलयनिवासिने निखिलामरसेव्याय नृसिंहाय मङ्गलम् श्रीरङ्गवेङ्कट महीधर श्रीयादगिरिनिलयाय नृसिंहाय मङ्गलम् घटिकाचल शृङ्गाग्र विमानोदर वासिने श्रीलक्ष्मि नृसिंहाय मङ्गलम् सुधावल्ली परिष्वङ्ग सुरभीकृत वक्षसे श्रीलक्ष्मि हृदयवासाय नृसिंहाय मङ्गलम् सर्वारिष्टविनाशाय सर्वेष्ट फलदायिने श्रीलक्ष्मि मनोहराय नृसिंहाय मङ्गलम् महागुरु मनः पद्म मद्यनित्यनिवासिने भक्तमनः निवासाय नृसिंहाय मङ्गलम्